ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ श्रीमन्नारायणीयं चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम्। हिरण्याक्षै पौत्रिप्रवरवपुषा देव भवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यः प्रारम्भः कशिपुमुररमराराति सदसि प्रतिज्ञामातेने तव किल वधार्तं मधुरिपो विधातारं घोरं स खलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रादहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा न दन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भिया यातं मत्वा स खलु जितकाशी निववृते ततोऽस्यः प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणे रधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्यं त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यन् तव चरणदास्यन्निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षा चिरममुम् गुरुप्रोक्तं च साविदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठन् किमिति परिपृष्टेऽथ तनये भवद्भक्तिवर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायान्नस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तत्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरोक्त्यो तद्गेहे किल वरुणपाशैस्तमरुणात् गुरोश्चासन् सान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्दः प्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमतिधीरो यमगदीत् अरे क्वासौ सकल जगदात्मा हरिरति प्रभिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम चतुर्विंशतितमं दशकं समाप्तम्।
नारायणाखिल गुरु भगवन्नमस्ते। नारायणाखिल गुरु भगवन्नमस्ते। अथ श्रीमन्नारायणीयं पञ्चविंशतितमं दशकं नरसिंहावतारवर्णनम्। स्तम्भे घट्टयतो हिरण्यकशिपो कर्णः समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः। श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात्। दैत्ये दिक्षु विसृष्टचक्षुषि महासंमृम्भिणी स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजा कारौ वपुस्ते विभो। किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फुर्जद्दवलोक्रग्रोमविकसद् वर्ष्मा समाजृम्भताः। तप्तस्वर्णसवर्णघूर्णदति रुक्षाक्षं सटा केसर प्रोत्कम्पप्रनिकुम्बिताम्बरमहो जीयात वेदौ वपुः। व्यातौ व्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमानसुमहा दंष्ट्रायुगोड्डामरम्। उत्सर्पद्वलिभिङ्गभीषणहनुं ह्रस्वस्थवीयस्तरग्रीवं पीवर दोषतोद्गतनख क्रूरांशु दूरोल्बणम्। व्योमोल्लङ्घि घनाघनोपमघन प्रध्वान निर्धावित स्पर्धालुप्रकरन्नमामि भवतस्तन्नारसिंहौ वपुः। नूनौ विष्णुरयन्निहन्म्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रं समुपाद्रवन्तमधृता दोर्भ्यां पृथुभ्याममुम्। वीरो निर्गलितोऽथ खड्गपलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवन ग्रासोद्यतन्त्वामहो। भ्राम्यतन्दिति जादमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारेऽथोरुहयुगे निपात्य नखरान् व्युत्खाय वक्षो भुवि निर्बन्धन्निधिगर्भनिर्भरगलद्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहुजगत् संहारि सिंहारवान्। त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्त्य दैत्यपटलिं चाखाद्यमाने त्वयि। भ्राम्यद्भूमिविकम्पिताम्बुदिकुलौ व्यालोलशैलोत्करम् प्रोत्सर्पत्सकचरं चराचरमहो दुःस्थामवस्थां दधौ। तावन्मांसवपाकरालवपुषौ घोरान्त्रमालाधरम् त्वामध्ये सबमिद्धकोपमुषितन् दुर्वारगुर्वारवम्। अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखा प्रत्येकमास्तोषत। भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः। शान्तस्त्वङ्करमस्य मूर्धि समदाः स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते नितवरल् लोकाय चानुग्रहम्। एवन्नाटितरौद्रचेष्टितविभो श्रीतापनीय विद्रश्रुत्यं तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते
तत्तादृन्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् इति श्रीमन्नारायणीये नरसिंहावतारवर्णनं नाम पञ्चविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।